इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सागर पोखरेलः। आदौ मुख्य वार्ताः। केन्द्रीय मन्त्रिमण्डलं ग्रीष्मकालिक सस्यानां कृते न्यूनतम समर्थन मूल्यं वर्धापयित्ं स्वीकृतिं प्रायच्छत्। केन्द्रीय मन्त्रिणा अनुराग ठाकुरेण एतस्याः घोषणा कृता। भारत वियतनाम देशयोर्मध्ये त्रिंशदुत्तर द्विसहस्र वर्षं यावत् रक्षा सम्बद्ध विषयेष् संयुक्तरूपेण हस्ताक्षरं जातम्। केन्द्रीय रक्षामन्त्री राजनाथ सिंहः वियतनामस्य स्वसमकक्षिणा सह द्विपक्षीय वार्तां कृतवान्। भारतीय रिजर्व बैंकेन प्रमुख कुशीदमितिः परिवर्तिता। ऋणदरः 50 आधार अंकानां वर्धनेन सह 4.9% अभवत्। राष्ट्रपतिः रामनाथ कोविन्दः श्वः जम्मूनगरे भारतीय प्रबन्धन संस्थानस्य पञ्चम दीक्षान्त समारोहं सम्बोधयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः नवदेहलीस्थ प्रगति मैदाने बायोटेक स्टार्टअप इति प्रदर्शन्याः उद्घाटनं करिष्यति। अपि च श्रीलंका देशस्य प्रधानमन्त्रिणा रानिल विक्रमसिंघे वर्येण प्रोक्तं यत् देशाय आवश्यक वस्तूनां कृते अग्रिम षड् मासाय न्यूनातिन्यूनं 5 अर्ब डॉलर परिमितं धनस्य आवश्यकता अस्ति। प्रियाः श्रोतारः, संकटम् इदानीमपि पूर्णतः न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु। अनवधानतां नैवाचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं सन्धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विशदीकृत्य। केन्द्रीय मन्त्रिमण्डलं ग्रीष्मकालिक सस्यानां कृते न्यूनतम समर्थन मूल्यं वर्धापयितुं स्वीकृतिं प्रायच्छत्। केन्द्रीय मन्त्रिणा अनुराग ठाकुरेण एतस्याः घोषणा कृता। इदानीं कृषकेभ्यः खरीफाभिधेयकस्य शस्येष् द्वाविंशत्युत्तर द्विसहस्रात् त्रयोविंशति ख्रीष्टाब्दीय शस्य वर्षाय अधिकं न्यूनतम समर्थन मूल्यं प्राप्स्यते। भारत वियतनाम देशयोर्मध्ये 30 उत्तर 2000 वर्षं यावत् रक्षा सम्बद्ध विषयेष् संयुक्तरूपेण हस्ताक्षरं जातम्। ध्यातव्यमस्ति यत् केन्द्रीय रक्षामन्त्री राजनाथ सिंहः वियतनामस्य आधिकारिक यात्रायां वर्तते। अमुना अद्य स्वीय प्रथम दिनस्य यात्रायां स्वसमकक्षिणा जनरल फान वान ग्यान इत्यनेन सह द्विपक्षीय वार्तां कृतवान्। अस्मिन् उपवेशने उभयोर्मध्ये रक्षा सम्बद्ध क्षेत्रीयं वैश्विकञ्च विषयान् प्रभावशालीकर्त्ं व्यावहारिक पक्षेष् व्यापक चर्चा कृता। अत्रैव वियतनामाय प्रदत्त 500 मिलियन डॉलरात्मकस्य ऋणसहायतायाः अपि अन्तिमरूपेण सहमतिः प्रकटीकृता। एतासां परियोजनानां क्रियान्वयनेन वियतनामस्य रक्षाक्षमतासु च वृद्धिः भविष्यति। भारतीय रिजर्व बैंकेन प्रमुख कुशीदमिति परिवर्तिता। ऋणदर 50 आधार अंकानां वर्धनेन सह 4.9% अभवत्। मौद्रिक नीति समिति सम्प्रत्येव ऋणदरे 40 आधार अंकानां वृद्धिम् अकरोत्। रिजर्व बैंकेन मुद्रास्फीते दर 6.7% सकल गृह उत्पादनस्य दरे 7.2% अनुमानं कृतम्। सकल गृह उत्पादस्य मिति 7.2% अनुमितम्। राष्ट्रपतिः रामनाथ कोविन्दः श्वः जम्मूनगरे भारतीय प्रबन्धन संस्थानस्य पञ्चम दीक्षान्त समारोहं सम्बोधयिष्यति। असौ श्वः द्विदिवसीय यात्रायां जम्मूं प्रस्थास्यति। तत्रैव अस्य समारोहस्य मुख्य अतिथिः भविष्यति। अस्मिन् दीक्षान्त समारोहे 70 छात्रेभ्यः उपाधयः प्रदास्यन्ते। अस्यां यात्रायां असौ प्रसिद्ध देवस्थानस्य वैष्णोदेव्याः अपि दर्शनं करिष्यति। संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः नवदिल्लीस्थ प्रगति मैदाने बायोटेक स्टार्टअप इति प्रदर्शन्याः उद्घाटनं करिष्यति। श्रीमोदी अवसरेऽस्मिन् जनसभाम् अपि सम्बोधयिष्यति। जैव प्रौद्योगिकी अनुसन्धान सहायता परिषदः मिलित्वा एतत् आयोजनं करिष्यतः। परिषदः दशवर्षपूर्त्यवसरे एषा प्रदर्शनी आयोज्यते। अस्य वर्षस्य विषयः स्टार्टअप नवाचार आत्मनिर्भर भारतम् इति प्रदत्तमस्ति। श्रीलंका देशस्य प्रधानमन्त्रिणा रानिल विक्रमसिंघे वर्येण प्रोक्तं यत् देशाय आवश्यक वस्तूनां कृते अग्रिम षड्मासाय न्यूनातिन्यूनं 5 अर्बुद डॉलर परिमितं धनस्य आवश्यकता अस्ति। रानिल विक्रमसिंघे अद्य संसदि भाषमाणः उक्तवान् यत् भोजनं इन्धनसहितं आधारभूत आवश्यकता प्रपूर्त्यर्थं धनस्य महती आवश्यकता अस्ति। अतः व्यवसायिनां श्रमिकाणां सर्वकारीयजनानां च धनप्रदाने विलम्बस्यापि सूचना प्रदत्ता। प्रधानमन्त्रिणा नरेन्द्रमोदिना पैराशूटिंग विश्वचषक प्रतियोगितायां स्वर्णपदक प्राप्त्यर्थं अवनी लेखरा वर्धापिता। श्रीमोदिना क्रीडिकायै शुभकामनापूर्वकं एषा उपलब्धि ऐतिहासिकी वर्तते इति प्रतिपादितम्। भारत दक्षिण अफ्रीका देशयोर्मध्ये 5 स्पर्धानां 20-20 श्रृंखला श्वः प्रारभ्यते। प्रथमा स्पर्धा श्वः सायं 7 वादने देहल्याः अरुण जेटली प्रांगणे क्रीडिष्यते। द्वितीय स्पर्धा जून मासस्य 12 दिनांके कटके। तृतीय स्पर्धा जून मासस्य 14 दिनांके। तुरिया स्पर्धा जून मासस्य 17 दिनांके राजकोटे। अन्त्या च स्पर्धा 21 दिनांके बेंगलुरु नगरे क्रीडिष्यते। अद्य विश्व महासागर दिवसः अस्ति। विश्वे विद्यमानानां महासागराणां अपि च तेषां संसाधनानां जागरूकता वर्धनाय एतत् दिनं प्रतिवर्षं जून मासस्य 8 दिनांके आमन्यते। दिवसस्यास्य उद्देश्यमस्ति यत् महासागरेषु मानवकार्यप्रभावविषये जनजागृति अपि च महासागराणां प्रबन्धनार्थं परियोजनानिर्माणे जनैक्यभावना वर्धनम् अस्ति। देशे राष्ट्रव्यापि सूच्यौषध प्रयोगस्य अभियानान्तर्गतं साम्प्रतं यावत् प्रायः 43,40,94,00,000 कोटिजनाः कोरोना सूच्यौषधं प्राप्तवन्तः। स्वास्थ्य परिवार कल्याण मंत्रालय समसूचयत् यत् विगते अहोरात्रे राष्ट्रे 94,14,00,000 जना सूच्यौषधं प्राप्तवन्त। स्वस्थता प्रतिशतता समेध्य 98.72 परिमिता संवृत्तास्ति। वार्तायाः अन्ते पुनरेकवारं मुख्य वार्ताः। केन्द्रीय मन्त्रिमण्डलं ग्रीष्मकालिक सस्यानां कृते न्यूनतम समर्थन मूल्यं वर्धापयितुं स्वीकृतुं प्रायच्छत्। केन्द्रीय मन्त्रिणा अनुराग ठाकुरेण एतस्याः घोषणा कृता। भारत वियतनाम देशयोर्मध्ये 30+2,000 वर्षं यावत् रक्षा सम्बद्ध विषयेषु संयुक्तरूपेण हस्ताक्षरं जातम्। केन्द्रीय रक्षामन्त्री राजनाथ सिंहः वियतनामस्य स्वसमकक्षिणा सह द्विपक्षीयवार्तां कृतवान्। भारतीय रिजर्व बैंकेन प्रमुख कुसीदमिति परिवर्तिता। ऋणदर 85 आधार अंकानां वर्धनेन सह 4.9% अभवत्। राष्ट्रपति रामनाथ कोविंद श्वः जम्मू नगरे भारतीय प्रबंधन संस्थानस्य 5वें दीक्षांत समारोहं संबोधयिष्यति। प्रधानमंत्री नरेन्द्र मोदी श्वः नवदिल्लीस्थ प्रगति मैदाने बायोटेक स्टार्टअप इति प्रदर्शन्याः उद्घाटनं करिष्यति। अपि च श्रीलंका देशस्य प्रधानमन्त्रिणा रानिल विक्रमसिंघे वर्येण प्रोक्तं यत् देशाय आवश्यक वस्तूनां कृते अग्रिम षड्मासाय न्यूनातिन्यूनं 5 अर्ब डॉलर परिमितं धनस्य आवश्यकता अस्ति इति वार्ताः।